भवादि प्रकरण पाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य 79 पाठः प्रवर्तते। विगते पाठे णीय प्रापणे इति धातोः ततः पूर्वेषां केषाञ्चित् धातूनां च रूपाणि निगदितानि। नी धातोः अनेके अर्थाः अपि विवृताः उपसर्गयोगवशात् अपि अर्थाः परिवर्तन्ते। तेषु केषाञ्चित् अर्थानाम् उदाहरणानि अपि प्रकटितानि एवं अन्यानि अपि बहूनि अर्थपरिवर्तनस्य उदाहरणानि भवितुम् अर्हन्ति। लोके भाषायाम् एतस्मात् धातोः निष्पन्नानाम् अनेकेषां कृदन्त प्रातिपदिक प्राकृतिक सुबन्तानां प्रयोगो लोके दृश्यते, अस्माभिर्व्यवह्रियते, श्रूयते च। त्रिचि प्रत्यये नेता, अणुली प्रत्यये नायकः, तत्र अभि परि इत्यादि उपसर्गयोगेपि अभिनेता प्रणेता परिणेता इत्यादयः प्रयोगाः भवन्ति। ल्युटि नयनम् उपनयनम्, उप इति उपसर्गपूर्वकस्य षोडशसु संस्कारेषु द्विजानां कृते प्रधानः संस्कारः उपनयनं भवति। यत्र बटुः उपनीयते आचार्यं प्रति वेदाध्ययनाय। यत्र गुरुकुले आचार्यः 12 वर्षाणि तानि तानि शास्त्राणि अध्यापयति बालम्। गुरुकुले 14 विद्याः अधीयन्ते अध्याप्यन्ते स्म। विद्याध्ययनानन्तरं स्नातकाः सन्तः ब्रह्मचारिणः गुरोः अनुमत्या गृहस्थाश्रमं प्रविशन्ति स्म। उपात्त विद्यो गुरुदक्षिणार्थी कौत्सः प्रपेदे वरतन्तु शिष्यः। स्मर्यते रघुवंशे आचार्यस्य वरतन्तोः शिष्यः विद्याग्रहणानन्तरं गुरुचरणेषु दक्षिणाः समर्पयितुं ताः दक्षिणाः कियती दक्षिणा आसीत्? गुरुणा कथिता दक्षिणा कियती आसीत्? 14 कोटयः स्वर्णमुद्राः। ताः आदातुं प्रसिद्धं दानवीरं परमोदारं महाराजं रघुम् उपेयाय। तमध्वरे विश्वजिति क्षितीशं निःशेष विश्राणित कोश जातम उपात्त विद्यो गुरुदक्षिणार्थी कौत्सः प्रपेदे वरतन्तु शिष्य। भवतु अधिकः विस्तरो न कर्तव्यः। अस्य धातोः अर्थविषये अग्रे सरामः। अथाजन्ताः परस्मैपदिनः। अतः अग्रे ये धातवः उच्यन्ते ते परस्मैपदिनः सन्ति। ते अनुदात्तेतः न सन्ति, स्वरितेतः न सन्ति, ङितः न सन्ति, ङीतः
न सन्ति। अतः न आत्मनेपदिनः न च उभयपदिनः। अतः शेषात् कर्तरि परस्मैपदम् इत्यनेन आत्मनेपद निमित्तहीनात् धातोः परस्मैपदं स्यात् परस्मैपदिनः सन्ति। तत्र प्रथमः अस्ति धेट् पाने। धेट् टित् वर्तते, टकारस्य संज्ञायां लोपे धातुः धे इति भवति। परस्मैपदी अस्ति लटि तिपि शपि अनुबंध लोपे अकारे परे धे इति एकारस्य एचो यवायावः इति अयादेशे रूपं भवति धयति। धयति इत्यस्य अर्थः पिबति। पाने अर्थे वर्तते बालः पयः धयति पिबति। अतएव स्तनन्धयः इति प्रयोगः। बालानां सुखबोधाय क्रियते तर्कसंग्रहः। तत्र बालपदस्य अर्थः कृतः। के बालाः? अधीत व्याकरण काव्य कोशादिः अनधीत न्याय शास्त्रः बालः न तु स्तनन्धयः। ये मातुः स्तन्यं पिबन्ति ते तत्र बालाः न विवक्षिताः। अतः लट् लटि रूपाणि भवन्ति धयति धयतः धयन्ति धयसि धयथः धयथ धयामि धयावः धयामः। अग्रे लिटि लकारे रूपाणि साधयितुं तत्र आत्वविधायकं सूत्रम् उपन्यस्यति। सूत्रमस्ति आदे च उपदेशे शेति। अत्र सूत्रे कानि पदानि सन्ति? आद् प्रथमैकवचनान्तम्, एचः षष्ठी एकवचनान्तम्, उपदेशे अशीति। एते द्वे अपि पदे सप्तम्येकवचनान्ते। तत्र धातोः इति पदम् अनुवर्तनीयम्। लिटि धातोरनभ्यासस्य इति सूत्रात्। तस्य धातोः इति पदस्य विशेषणं वर्तते एचः इति पदम्। अतस्तत्र तदन्त विधिर्भवति। तदन्त विधिना अर्थो जायते एजन्तस्य धातोः। तस्य अन्वयः भवति एचः। एचः अन्वयः जातः धातोः आत्। आत् इत्यनेन आत् आत्वम् आकारादेशो भवति। एजन्तस्य धातोः आकारादेशो भवति अलोन्त्यस्य इति परिभाषया स आदेशः अन्त्यस्य आकारस्य स्थाने भविष्यति। कुत्र उक्तम्? अशीति। अशीति इत्यस्य अर्थो विवृतः न तु शीति। तेन ज्ञायते यत् अशीति इत्यत्र प्रसज्य प्रतिषेधो वर्तते न तु पर्युदाशः। यद्यपि प्रसज्य प्रतिषेधे गौरवं भवति, असमर्थ समास कल्पना कर्तव्या भवति, वाक्य भेदो भवति, तथापि इष्ट सिद्ध्यर्थं क्वचित् गौरवम् अपि स्वीकर्तव्यम् एव। अतः इष्ट सिद्ध्यर्थम् अत्र अशीति इत्यस्य अर्थो विवृतो वर्तते न तु शीति। यदि पर्युदाशः स्यात् तर्हि अशीति इति पदस्य अर्थः कः स्यात्? सिद्ध भिन्न तत्सदृश प्रत्यये परतः। सामान्यतया सिद्ध भिन्ने प्रत्यये परतः इत्यर्थः स्यात्। तदा इदम् आत्वम्
प्रत्यय निमित्तकम स्यात्, प्रत्यय रूप पर निमित्तकम स्यात्, तर्हि प्रत्यये परे सति एव आत्वं विधातुं शक्येत। पूर्वं प्रत्यय विधानम तदनन्तरं तन्निमित्तकम आत्मविधानं कर्तव्यं भवेत्। तथा च ग्लै म्लै हर्षक्षये इति एजन्तो धातुः वर्तते, तस्मात् धातोः आतश्चोपसर्गे इति उपसर्गपूर्वकात् आकारान्तात् ग्ला म्ला इति धातोः कः प्रत्ययः विधातव्यः अस्ति, स विधातुं न शक्येत। कुतः? कः प्रत्ययो भवति? आदन्तात् धातोः। ग्लै म्लै इति एजन्तो धातुर्वर्तते, तस्य आत्वं प्रथमं कर्तव्यं, तदनन्तरं क प्रत्ययः भविष्यति। परन्तु आत्वं भवति प्रत्यये परे, चिद्भिन्न प्रत्यये परे। अतः कदा भविष्यति क प्रत्यय विधानं? यदा पूर्वम् आत्वं स्यात्। आत्वं कदा भविष्यति? यदा पूर्वं क प्रत्ययः स्यात्, तदा अन्योन्याश्रयः आपद्येत। तस्मात् क प्रत्यय विधानम् अशक्यं भवेत्। क प्रत्यय विधानाभावे शुक्लः इति रूपं साधयितुं न शक्येत। अतः शुक्लः इत्यादि इष्टप्रयोग सिद्ध्यर्थम् अत्र पर्युदासः नाश्रितः, किन्तु प्रसज्य प्रतिषेध एव। अतएव उक्तं न तु शिति। शिति परे तु न भवति। शिति इत्यत्रापि यथा पूर्वम् उक्तं ष्ठिबुक्लमुचमां शिति इत्यत्र शिति इति पदे बहुव्रीहिर्नास्ति, तथैव अत्रापि अशिति इत्यत्र यत् उत्तरपदं वर्तते शिति इति, तत्रापि बहुव्रीहिर्नास्ति, अपितु कर्मधारयः। शौचासौ इच्च इति षित्, न षित् अषित्, तस्मिन् अशिति। अर्थात इत संज्ञक शकारादौ प्रत्यये न भवति। तेन किं भवति? लिटि लकारे भावे प्रत्यये लिटि लकारे आत्मने पदे प्रथम पुरुषैक वचने तस्य स्थाने एषादेशे कृते एषः शिति सत्यपि, एष प्रत्ययः शित वर्तते, तथापि तत्र अयं निषेधो न प्रवर्तते, यतो हि तत्र इत संज्ञक शकारः आदिः नास्ति। अतः जगले इत्यादि सिद्ध्यर्थम अत्र बहुव्रीह्याश्रयणम् अकृत्वा कर्मधारयाश्रयणं कृतम्। एवं च सूत्रस्य अर्थः स्पष्टः संजातः। यो धातुः उपदेशे, सूत्रे उपदेशे इति पदं वर्तते, तस्य अन्वयः एचः इत्यनेन कर्तव्यः। यह धातुः उपदेशे एजन्तो वर्तते, उपदेशे एव एजन्तत्वं ग्राह्यम्। यदि उपदेशे एजन्तः नास्ति, पश्चात् गुणादौ जाते एजन्तो भवति, तदा तत्र इदं सूत्रं न प्रवर्तते। यथा ची धातुः जी धातुः इकारान्तः अस्ति, तस्य आर्धातुके प्रत्यये गुणे एकारान्तो भवति, चे जे तस्य आत्वं न भविष्यति। यह धातुः उपदेशे एव, उपदेशावस्थायाम् एव एजन्तो वर्तते, तस्य धातोः आकारस्य एचः स्थाने आकारादेशो भवति, किन्तु शिति प्रत्यये परे न भवति। तेन इदम् आत्मविधानम् अनैमित्तिकम् अस्ति। प्रत्ययः अत्र निमित्तं नास्ति, अनैमित्तिकत्वात् पूर्वमेव प्रत्ययोत्पत्तेः पूर्वमेव भवति। यत्र षित् प्रत्ययो विवक्षितो
नास्ति तत्र तत्र आत्वं प्रवर्तते। सूत्रार्थे स्पष्टता आगता। उपदेशे एजन्तस्य धातुः आत्वं स्यात्। उपदेशावस्थायां यो धातुः एजन्तः तस्य आकारादेशो भवति न तु शिति। शिति अर्थात इत्संज्ञक शकारादौ प्रत्यये परतस्तु न भवति। अग्रे णलः स्थाने लिटि लकारे प्रथम पुरुषैक वचने तिपः स्थाने मिपश्च स्थाने णलादेशो भवति। तस्य णलः स्थाने औकारादेश विधानाय सूत्रम उपन्यस्यते। आत औ णलः आदन्ताद् धातुः णलः औकारादेशः स्यात्। आतः इति पंचम्यक वचनम धातोः इत्यस्य विशेषणम तदंत विधिः अतश्च अर्थो भवति आदन्तो यो धातुः तस्मात् धातोः परो यो णल् तस्य णलः स्थाने औ औकारः आदेशो भवति। औ इति लुप्त विभक्तिकं पदं वर्तते। प्रथमा विभक्तिर्लुप्ता वर्तते। णलः इत्यत्र षष्ठी वर्तते तेन णल् स्थानी भवति। औ इति आदेशः अस्ति। णलः स्थाने औकारः आदेशो भवति। कस्य णलः स्थाने? यः णल् आदन्तात् धातोः परः भवति। अंगाधिकारे इदं सूत्रं वर्तते तेन अंगस्य इति अनुवृत्तं तच्च आतः इति पंचम्यन्त पदस्य सन्निधाने पंचम्यन्ततया विपरिणम्यते। आतः इति अंगस्य विशेषणं भवति। विशेषणे तदन्त विधिर्भवति तेन अर्थो जायते आदन्तात् अंगात् परस्य। तच्च अंगम अत्र धातुरेव भवति यतो हि धातुरेव णलः प्रकृतिः भवितुम् अर्हति। अंगात् परस्य णलः औकारादेशः। तस्मात् अंगात् परः णल् भवितुम् अर्हति धातोः परः एव। धातोः लिट् भवति लिटः स्थाने तिप् भवति तिपः स्थाने णल् भवति। अतएव तात्पर्यार्थो लिखितः वृत्तौ आदन्तात् धातोर्णलः। भवतां मनसि आशंका न उत्पद्येत यद् धातोः इति पदम् अत्र कुतः आगतम्। एतदर्थं व्याख्यानं कृतम्। अंगाधिकारे सूत्रम् अंगस्य विशेषणम् आतः इति अतः आदन्तात् अंगात् इत्यर्थो जातः। तच्च अंगम धात्वतिरिक्तं किमपि भवितुं नार्हति धातुरेव भवितुम् अर्हति नलः प्रकृतित्वात्। अतः अर्थः कृतः आदन्तात् धातुः। नलः औकारादेशः स्यात्। एवं च आभ्यां सूत्राभ्यां यद् रूपं साध्यते लिटि लकारे प्रथम पुरुषैक वचने तद् रूपं लिख्यते दधौ। दधौ इति रूपं लिटि लकारे प्रथम पुरुषैक वचने साधितं। कथं? धातुः कः वर्तते? धेट्। तस्य धातोः आदेच उपदेशे शिति इत्यनेन उपदेशे एजन्तस्य धे इत्यस्य तकारस्य तु संज्ञा लोपो जातः। धे इति अवशिष्टः स एजन्तः। तस्य धातोः एकारस्य स्थाने आकारादेशः कृतः। तर्हि किं रूपं जातं? धा। तस्मात् धा धातोः लिटि लकारे लिटः स्थाने प्रथम पुरुषैक वचने तिपि प्रत्यये तिपः स्थाने परस्मैपदानां णलतु शुस्थलतु च णल्बमाः इति णलादेशे अनुबंध लोपे धा अ इत्यत्र लिटि धातोरनभ्यासस्य इति धातोर द्वित्वे धा धा अभ्यास कार्ये अभ्यासे ह्रस्व इति ह्रस्वे धकारस्य जस्त्वे दकारे द धा इत्यत्र णलः स्थाने औकारादेशं विधातुं सूत्रम् उपन्यस्यते। आत औ णलः इति
आदंतो यो धातुः धा इति तस्मात् परः यः णल् तस्य अणलः स्थाने णलः यः अकारः तस्य अकारस्य स्थाने औकारादेशः क्रियते औकारादेशे कृते रूपं जातं दधा औ आकारस्य औकारस्य च द्वयोः स्थाने वृद्धिः वृद्धिरेचि आ औ इत्यनयोः स्थाने एकः वृद्धिः औ औ इति एका वृद्धिर्भवति वृद्धौ कृतायां रूपं सिद्धं दधौ सिद्धिः अवगता धा लिट् लिटः तिप् धा ति तिपः णल् धा धा इति सिद्धित्वं धा धा अभ्यास कार्यं दधा अतः नलः इति नलः औकारादेशः दधा औ वृद्धिः दधौ एवं रूपं साधनीयम् अग्रे द्विवचने तसः स्थाने अतुसी आदेशे बहुवचने झे स्थाने उसी आदेशे किं भवति रूपं धा अतुस् धा उस् अत्र आकारस्य लोप विधानार्थं सूत्रम् उपन्यस्यते किमस्ति सूत्रम् आतो लोप इति च अर्थः कः अजाद्योः आर्धधातुकयोः किङिदिटोः परयोरातो लोपः स्यात् सूत्रे आतः इति षष्ठे एकवचनान्तं तस्य लोपः इत्यनेन अन्वयः लोपः इति प्रथमैकवचनान्तम् अतः आतो लोपः अनयोः पदयोः अर्थो जातः आतो लोपः स्यात् आकारस्य लोपो भवति कुत्र भवति आकारस्य लोपः इति च इति परे अपि भवति चकारेण ज्ञायते यत् अन्यत्रापि भवति तर्हि अन्यत्र कुत्र भवति यत्र भवति स अर्थः प्रकटितः अजाद्योः आर्धधातुकयोः किङिदिटोः आर्धधातुके इत्यधिकार सूत्रं वर्तते तस्य अनुवृत्तिरस्ति दीङो युडचि किङिति अस्मिन् सूत्रे अचि इति पदम् अस्ति तत् अनुवर्तते किङिति इति अस्ति तदपि अनुवर्तते अचि इति यद् अनुवृत्तं तत् आर्धधातुके इति पदस्य विशेषणं विशेषणे तदन्त विधिं बाधित्वा सप्तम्यन्त वर्णवाचितया तदादि विधिर्भवति अतः अचि इत्यस्य अर्थः जातः अजादिः अजादिश्च अजादि च यत् आर्धधातुकं तत् कित् अपि अस्ति ङित् अपि अस्ति अतः कित् ङित् इत्यपेक्षया द्विवचनं कृतम् अजाद्योः आर्धधातुकयोः किङितोः अग्रे सूत्रे अस्ति इति च इति परे अपि स तु अजादिः अस्त्येव आर्धधातुका वैभो भवत्येव आर्धधातुकस्यैव भवति इडागमः सार्वधातुकस्य तु न भवति अतः अस्य सूत्रस्य अर्थः जातः अजाद्योः आर्धधातुकयोः किङिदिटोः किङिदिटोः इत्यत्र किङितोः इति यदि पृथक् क्रियते इति इति यदि पृथक् क्रियते तर्हि अर्थे अधिकतया स्पष्टता आयाति आचार्येण ग्रन्थकृता तु सर्वाणि योजयित्वा एकत्रैव अर्थः कृतः किङिदिटोः परयोः इति
परंतु इट तु कित ङित नापि भवति तदापि तत्र परतः आकार लोप विधानार्थम इति पृथक् ग्रहणं कृतम् इति च इति परे अपि भवति स कित ङित भवतु न वा भवतु यथा थलः इडागमो भवति थलः इडागमे कृते सः यः अजादि ही वर्तते इथ तस्मिन् परे अनेन सूत्रेण आकार लोपो विधातव्यः किंतु सः न कित वर्तते नापि ङित वर्तते अन्ये ये लिटि प्रत्ययाः सन्ति अतुसादयः ते कितः सन्ति असंयोगाल् लिट् कित् इत्यनेन परन्तु इथ तु कित नास्ति तत्रापि आकार लोपः इष्टः अस्ति अतएव सूत्रे इति च इति पृथक् ग्रहणं कृतम् तेन सूत्रस्य अर्थः कः स्पष्टतया करणीयः इति परे आकारस्य लोपो भवति किंच अजाद्योः आर्धातुकयोः किङिदिटोः परतः अपि आकारस्य लोपो भवति यथा अतुस् वर्तते अजादि आर्धातुकं कित् तत्र परे भवति एवमेव उसी परे भवति तथैव मध्यम पुरुष द्विवचने अथुसि बहुवचने उत्तम पुरुष द्विवचने बहुवचने च व म परयोः तत्र इडागमात् अजादित्वम् आयाति किंतु थलः कित्वा भावेपि ङित्वा भावेपि इडागमेन अजादित्वात् तस्मिन् इति परे अपि अनेन सूत्रेण आकार लोपो विधातव्यः अतुसि उसी अथुसि अ प्रत्यये परे इडागम विशिष्ट इव इम अनयोः प्रत्ययोः परतः अजाद्यार्धातुक कित्वात् भवति आकार लोपः किंतु मध्यम पुरुषैक वचने थलि इति परतः भवति आकार लोपः तेन धातोः धा अतुस् इत्यत्र आकारस्य लोपः प्राप्तः अनेन सूत्रेण किंच लिटि धातोरनभ्यासस्य इत्यनेन द्वित्वम् अपि प्राप्तं द्वयोः प्राप्त्योः परत्वात् द्वित्वं बाधित्वा लोपः प्राप्तः तम लोपं बाधित्वा द्वित्व विधानार्थं सूत्रं पूर्वम् उक्तं दुर्वचने चे द्वित्व निमित्ते अचि परे अच आदेशो न स्यात् द्वित्वे कर्तव्ये द्वित्व निमित्तम अच वर्तते अतुस् अजादि ही तत्र द्वित्वमपि प्राप्तम् आलोपोपि प्राप्तः तत्र यावत् द्वित्वं कर्तव्यं तावत् अजादेशः आलोपो न भविष्यति पूर्वं द्वित्वं भविष्यति द्वित्वं कृत्वा द्वित्वादि कार्यं विधाय अभ्यास कार्यं विधाय दधा इति रूपं साधयित्वा दधा अतुस् इत्यस्याम् अवस्थायाम् आतो लोप इति च इति सूत्रेण आकार लोपो विधातव्यः आकार लोपे कृते दध अग्रे अतुस् सम्मेलने दधतुस् उत्ते विसर्गे दधतु एवमेव बहुवचने दधुः मध्यम पुरुषैक वचने थलः इडागमे दध इथ अत्र इति परे ङित् नास्ति कित् नास्ति तथापि इट् परः अस्ति तस्मिन् परे आकार लोपः दधिथ परन्तु अत्र इड् भवति विकल्पेन भारद्वाज नियमेन धा धातुः अनिट् वर्तते क्रादि नियमात् नित्यम् इडागमः प्राप्तः तस्य अचस्तास्वत् हल्य नितो नित्यम् इत्यनेन निषेधः प्राप्तः तं बाधित्वा ऋडितो भारद्वाजस्य इति नियमेन ऋदन्तादेव थलो नेट् भारद्वाजस्य मतेन तेन अन्यस्य भारद्वाज मते स्यादेव इति विकल्पेन इडागम पक्षे आकार लोपे दधिथ इडागमा भावे आकार लोपो न दधाथ द्विवचने अथुसि परे आकार लोपे दधथुः बहुवचने अप्रत्यये परे आकार लोपे दध उत्तम पुरुषैक वचने णलि णलः आतौ नलः इति औकारादेशे वृद्धौ दधौ द्विवचने बहुवचने च इडागमे कृते आतो लोप इति च इति आकार लोपे दधिव दधिम इति रूपे सिद्ध्यतः एवं च एकवारं सर्वाणि रूपाणि सहैव वक्तव्यानि
लिटि लकारे रूपाणि भवन्ति दधौ दधतुः दधुः दधिथ दधाथ दधतुः दध दधौ दधिव दधिम भवतु। अत्रैव पाठ विरामः। ओम शांति।